पुरुषविन्यासवाभ्यो नमः। विन्यासवाभ्यमाविन्यासवाभ्यस्तांशः जग्रामि जग्रण्यजस्तभायं जदिन्द्रियं ततमजयमहे। ॐ ग्रामदेवताय नमो ग्रामदेवताय मावाहयामि। ग्रामदेवताय इष्टदेवताय नमः। इष्टदेवताय मावाहयामि। इष्टदेवताय पञ्चदेवताय यः गच्छ यः तिष्ठ यः सन्निहितो आसनं पादासनाय नमः। ॐ श्री महन्ताय आसनं पादासनं नमो। हृदय भारतीय श्रीष्टदेवताय आसनं पादासनं पादासनं स्थापयामि। सर्वाः गङ्गाय नमः। ॐ नमो श्री सोमाय नमः। ॐ चन्द्राय नमः। ॐ गणमण्डलाय नमः। ॐ रसकलाय नमः। ॐ मण्डलाय नमः। ॐ ज्योतिमण्डलाय नमः। ॐ रूपमण्डलाय नमः। ॐ वाणिहिरण्यवृक्ष नमः। लक्ष्मीनारायण चतुर्भुजाय नमः। ॐ अश्विन्यादि सदस्याय नमः। साख्यतासमासाय नमः। रव्यादि सप्तवाराय नमः। ॐ नमो श्री मुसिकवाहनाय नमः। ॐ मुसिकाय नमः। ॐ हरिहरन्दाय नमः। ॐ वासुदेवाय नमः। ॐ श्रीगोविन्दाय नमः। श्वेतकल्पाय नमः। श्वेतवराहाय नमः। ॐ हरिहरन्दाय नमः। श्री गणपति व्याकर्मणे श्री गणेशाय नमः। मम देवाय निर्मलं च सर्वसुखं समाजं सम्पादनं चिरसंश्रयणं स्नापयामि देवानां रायुषं नन्देव रायुषं शिवज्ञया हिमतिमकन्यकं कान्धेकं ओम रेक्षणं रेक्षणं संतारणं चारुणं लोकं सिद्धेकं सिद्धं तस्मिमसे। ओम रेक्षणं रेक्षणं देवं रूपाय नमो नमः। माघायं सर्वलेपनं रूपाय नमो नमः। देवाय नमो नमः। भूदीपं देवस्वरूपं रूपं एवं वस्तुविजितं ब्राह्मणभ्यो समं भवतु। राज्यं प्रियारं संजीवस्त्वास्मिन्यादि सदस्यानि क्षेत्राणि वैशाखेदासमासाय जातितारकालको होति बीजकलकोऽस्तु। ओम नमः विष्णुः शुभं वरदं शिवं सुरभ्यां रसनं वदनं ध्याय द्वारिकाय।